देख मैं मंगलाचरण। नमोस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। राजा अजयति सुग्रीवो राघवेणाभिपालितः। दासोऽहं कौसलेन्द्रस्य रामस्याकृष्टकर्मणः। हनुमान् शत्रुसैन्ये अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। रामाय रामचन्द्राय रामभद्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। भवन्तः सर्वे जानन्त्येव यत् पूज्यपादानां पंडित धौरेयानां सर्वशास्त्रार्थ तत्वज्ञानां अस्मद्गुरुचरणानां आचार्य राम मनोहर मिश्र महाभागानां पुण्यस्मृतौ व्याख्यानमाला अस्माभिः सर्वैः समायोजिता विद्यते। सर्वप्रथमं येषां पूज्यपादानां गुरुचरणानां पुण्यस्मृतिम् अभिलक्ष्य इयं व्याख्यानमाला आयोजिता, तेषां पंडित वरेण्यानां गुरुचरणानां पुण्यस्मृतौ तेषां चरणयोः सश्रद्धं श्रद्धांजलिम् अहं समर्पयामि। कथं भूताः ते आसन्, कीदृशं वैदुष्यं पूज्यपादानां पंडितप्रवराणां मिश्र महाभागानां वैदुष्यमासन् आसीत् इति भवन्तः सर्वे अवगच्छन्त्येव। नैके शिष्याः इदानीं तेषां चरणयोः विद्याम् अवाप्य समस्तेपि विश्वस्मिन् सम्प्रति व्याख्यानं कुर्वाणाः शिष्याः सन्ति। तेपि पंडितवरेण्याः सन्ति। एवं भूताः अस्माकं गुरुचरणाः पंडितप्रवराः मिश्र महाभागाः आसन्। शिष्यमण्डल्यां मयि तेषां प्रीतिः मन्येऽहं सर्वतो भावेन अधिका आसीत्। तेषां चरणयोः काश्यां समग्रं व्याकरणशास्त्रम् अधीत्य अभ्यासं च विधाय मया सम्प्रति व्याकरणशास्त्रानुष्ठानं काश्यां तेषां संस्मरणाय क्रियते। ते महान्तः आसन्। अतः तेषां पूज्यपादानां मिश्र महाभागानां अध्यापन शैली अत्यन्तं सुष्ठुतमा आसीत्। ते यदा कदाचित् ग्रंथान् पाठयन्ति स्म तदा अत्यन्तमपि शैली सुष्ठुतमा आसीत्। कश्चन छात्रः नूतनः यदि कदाचित् तेषां समीपे आगच्छति स्म तदा सरलया भाषया ते अध्यापनं कुर्वन्ति स्म। नैकेषु ग्रन्थेषु तेषाम् अबाधित गतिः आसीत्। तेषु ग्रन्थेषु अत्यन्तं प्रियतमः कश्चित् ग्रन्थः आसीत् तदा परिभाषेन्दुशेखरः। तत्रापि भूतिटीका काश्यां न दरीदृश्यन्ते नाहम् इदानीम् अवगच्छामि अवलोकयामि
यद्भूति टीकायां यादृशं पांडित्यं तेषां पार्श्वे आसीत्, यादृशं वैदुष्यं तेषां जीवने आसीत्, तादृशं वैदुष्यं सम्प्रति न विश्वस्मिन् अस्माभिः भूति टीकायाम् अवलोक्यते। अतः व्याख्यानात् पूर्वं तेषां चरणयोः बारंबारं श्रद्धांजलिं समर्प्य अहं प्रकृतम् अनुसरामि। अस्यां व्याख्यानमालायां नैके विद्वांसः संवेताः सन्ति भविष्यन्ति च। इयं व्याख्यानमाला यद्यपि सप्ताहम् अभिलक्ष्य प्रवर्तमाना विद्यते, किन्तु मन्येऽहम् इयं व्याख्यानमाला मासं यावत् प्रचलिष्यति। सितंबर मासस्य 20 दिनाङ्कं यावत् तस्मिन् दिनाङ्के तेषां निर्वाण दिवसः। अतः निर्वाण दिवसं यावत् मन्येऽहं समग्रेऽपि विश्वस्मिन् इयं व्याख्यानमाला भूति पदार्थं भूति टीकाम् आश्रित्य इयं व्याख्यानमाला प्रचलिष्यति, अस्माभिश्च प्रचाल्यते। विशेषतः ये विद्वांसः क्रमशः एतस्यां व्याख्यानमालायां सम्मिलिताः संवेताः भविष्यन्ति, तेषु विद्वत्सु अद्य अहम् एतस्यां व्याख्यानमालायां सम्मिलितो अस्मि। श्वः अग्रिमे दिने अत्यन्तम् अस्माकं स्नेहभाजः यदुवीरस्वरूप ब्रह्मचारिणः इदानीं दरभंगा विश्वविद्यालये कार्यं कुर्वाणाः ते सन्ति। तेऽपि अवगच्छन्ति गुरुचरणान्। तेषां व्याख्यानं श्वः भविष्यति। ततोपि श्वः परश्वः अस्माकं मित्रमणयः जे तेषां चरणयोः सन्निधिं प्राप्य समग्रं व्याकरणशास्त्रम् अधीतवन्तः, अभ्यासं कृतवन्तः एवं भूताः अस्माकं मित्रमणयः आचार्याः लाल बहादुर राष्ट्रीय संस्कृत विद्यापीठस्य आचार्याः व्याकरण विभागीयाः प्रोफेसर राम सलाही द्विवेदी महाभागाः तेषामपि व्याख्यानं भविष्यति अस्यां व्याख्यानमालायाम्। एतस्मिन् क्रमे नैके विद्वांसः अत्र समवेताः सन्नद्धाः भविष्यन्ति। तेषु विद्वत्सु जयपुर परिसरे केंद्रीय विश्वविद्यालये व्याकरण विभागे कार्यं कुर्वाणाः सन्ति। अस्माकम् अनुजाः आचार्याः विष्णुकांत पांडे महाभागाः, तेषाम् अपि व्याख्यानम् एतस्यां व्याख्यानमालायां भविता। तेऽपि गुरुचरणानां सन्निधौ व्याकरणशास्त्रम् अधीतवन्तः, अभ्यासं कृतवन्तः। एवं भूताः नैके विद्वांसः अत्र विराजन्ते। तेषां सर्वेषां विदुषाम् एतस्यां व्याख्यानमालायां व्याख्यानानि भविष्यन्ति। एवमेव महोबा नगरे चरखारी राजकीय स्नातकोत्तर महाविद्यालये अस्माकम् अनुजाः इदानीं कार्यं कुर्वाणाः सन्ति। तेऽपि गुरुचरणानां सन्निधौ अध्ययनं कृतवन्तः। वैदुष्यं सर्वत्र ते प्रसारयन्ति। सम्प्रति पश्चिमक्षेत्रे उमाशंकर त्रिपाठीवर्याः तेषामपि व्याख्यानमत्र सुनिश्चितं विद्यते। एवं रीत्या नैकेषां विदुषाम् अत्र व्याख्यानानि भविष्यन्ति। अतः अत्र ये केचन प्रत्यक्षरूपेण समवेताः सन्ति एतस्मिन् अन्तर्जाले, तेषां सर्वेषाम् अहं हृदयेन स्वागतं व्याहरामि। विशेषतः न केवलं भारतस्य विद्वांसः एतस्यां व्याख्यानमालायां संवेताः भविष्यन्ति, अपि तु अमेरिका नगरे राधा बिलेंडेर्मान् इति नाम्ना विख्याता सा सुश्री राधा बिलेंडेर्मान् कदाचित् अस्माकं सन्निधौ व्याकरणशास्त्रस्य अध्ययनं कृतवती। ते प्रशिष्या इदानीं सा वर्तते प्रशिष्या। अतः न केवलं शिष्याणां व्याख्यानम् अपि तु शिष्य प्रशिष्याणामपि व्याख्यानं भविष्यति। अतः राधा बिलेंडेर्मान्
अमेरिका नगरे इदानीं शोधकार्यं करोति तासामपि व्याख्यानम् एतस्यां व्याख्यानमालायां भविष्यति इति मया बारं संसूच्यते। तर्हि अस्माकं सर्वेषां विदुषां महत् सौभाग्यं वर्तते यद् गुरुचरणानां पुण्यस्मृतौ परिभाषेन्दुशेखरस्य भूतिटीकाम् आश्रित्य अत्र व्याख्यानानि भविष्यन्तीति सुनिश्चितं विद्यते। विशेषतः अस्य संस्कृतशौर्यम् इति अन्तर्जालस्य ये सञ्चालकाः भवन्ति तेपि अस्माकम् अत्यन्तं स्नेहभाजः राजकुमारमहाभागाः। तेभ्यः अहं धन्यवादं प्रयच्छामि ये मत्साहाय्यम् इदानीं कुर्वन्ति अन्तर्जालमाध्यमेन। गुरुचरणानां पुण्यस्मृतौ तेषां साहाय्यं सर्वथा चिरस्मरणीयं भविष्यति। ये केचन विद्वांसः सन्नद्धाः सन्ति तेषां साहाय्यं सर्वथा मनसि न केवलम् अपितु गुरुचरणानामपि मनसि अनुदिनं गुरुवर्यान् अहं पश्यामि। शरीररूपेण विराजमानाः न सन्ति काश्यां किन्तु तेषां सन्निधिः सर्वत्र अस्माभिः अवलोक्यते। महत् सौभाग्यम् अस्माकं सर्वेषां काशीस्थविदुषाम् एवञ्च अन्यस्मिन् क्षेत्रे वर्तमानानां सर्वेषां विदुषां च इदं महत् सौभाग्यं वर्तते। प्रकृतम् अनुसरामि। सर्वान् विदुषः अभिनन्द्य सम्प्रति प्रकृतम् अहम् अनुसरामि। परिभाषेन्दुशेखर ग्रन्थः नैकाः परिभाषाः सन्ति एतस्मिन् ग्रन्थे। अयं ग्रन्थः अत्यन्तं प्रियः आसीत् गुरुचरणानाम्, अतएव भूतिपदार्थविमर्शः इति विषयः अस्माभिः निश्चितः। तर्हि यदागमास्तद्गुणीभूतास् तद्ग्रहणेन गृह्यन्ते एतस्याः परिभाषायाः भूतिटीकाम् आश्रित्य अद्य व्याख्यानम् अस्माभिः प्रदीयते। तत्र यदागमास्तद्गुणीभूताः तद्ग्रहणेन गृह्यन्ते वा या परिभाषा वर्तते एतस्याः परिभाषायाः प्रयोजनं किमस्ति? किमर्थम् इयं परिभाषा नागेशभट्टेन आरब्धा? यदागमास्तद्गुणीभूतास्तद्ग्रहणेन गृह्यन्ते इयं परिभाषा किमर्थम् आरब्धा परिभाषेन्दुशेखरे? सर्वप्रथमम् एतस्याः परिभाषायाः प्रयोजननिरूपणप्रसङ्गे नागेशभट्टः सर्वप्रथमं लिखति ननु प्रणिदापयति इत्यादौ दारूपस्य विधीयमाना घुसंज्ञा दापेर्न स्याद् अत आह यदागमास्तद्गुणीभूतास्तद्ग्रहणेन गृह्यन्ते इति। तर्हि सर्वप्रथमम् अस्माभिः सर्वैः विज्ञेयं प्रणिदापयति इत्यत्र नेह नस्य अणत्व विधानार्थम् इयं परिभाषा आवश्यकी वर्तते। किन्तु प्रणिदापयति इत्यस्य सिद्धिः कथं भवति? सिद्धिं विना परिभाषायाः प्रयोजनं सम्यक्तया नैव आगमिष्यति। अतः सर्वप्रथमं प्रणिदापयति इति प्रयोगस्य अन्वाख्यानम् अस्माभिः क्रियते। तत्र प्रा उपसर्गः नी उपसर्गः दा धातुः वर्तते डुदाई दाने। डुदाई दाने इति धातुः। तत्र धातौ उपसर्गद्वयम्, एकः प्रा इत्युपसर्गः, द्वितीयः नी इत्युपसर्गः। प्रा नी उपसर्गपूर्वकः अयं दा धातुः दाने वर्तते। एतस्मात् धातोः प्रयोजकव्यापारे प्रयोजकवृत्तिः यः व्यापारः तादृशं व्यापारम् अभिलक्ष्य हेतुमति च सूत्रेण अत्र इणिच् प्रत्ययः आदौ क्रियते। इणिच् प्रत्ययस्य संजाते प्रा नी दा इणिच् एतस्याम् अवस्थायां तत्र अर्त्र ह्री ब्ली क्नुय् क्षमाय्यातां पुगणौ इति सूत्रेण इणिच् प्रत्ययस्य सत्वे आकारान्तो दीर्घ अकारान्तो यो धातुः दा धातुः तं दा धातुम् अभिलक्ष्य उद्दिश्य अत्र पुगागमः अस्माभिः क्रियते। यदि पुगागमः क्रियते तदा प्रा नी दाप इ एतादृशी स्थितिः अत्र संजाता वर्तते। प्रा नी दाप इ एतादृशी स्थितिः। एतस्यां परिस्थितौ
लंबायमानम एकम सूत्रम अणत्व विधायकम नेर गद नद पत पद घूमास्यति हंति याति वाति द्राति प्साति बपति भाति साम्यति चिनोति देगधिश्च एतादृशम सूत्रम इदम सूत्रं किं करोति उपसर्गस्थात् निमित्तात् परस्य नेह नस्य अणत्वं स्यात् गदादिषु परेषु तर्हि गदादिषु परेषु एतस्य इदं व्याख्यानं वर्तते यद् गद नद पत पद घू मास्यति तर्हि घू संज्ञकस्य धातोः सत्त्वे उपसर्गस्थात् निमित्तात् परस्य नेह नस्य अणत्वं भवति इति सूत्रार्थः तस्य नेर्गद नद पत घूमास्यति एतस्य सूत्रस्य अयम् अर्थः सम्पद्यते। तत्र घू संज्ञक घू पदेन किं ग्राह्यं घू शब्दः पारिभाषिकः कस्य बोधकः अयं शब्दः इति जिज्ञासायां सर्वप्रथमं सूत्रमस्माभिः स्मर्यते दादा घोदाप इति सूत्रम्। तर्हि दाधा घोदाप इत्यस्मिन् सूत्रे दा धा घू अदाप एतादृशः विच्छेदो वर्तते सूत्रे। विश्लेषणं दा धा तदनन्तरं घू तदनन्तरम् अदाप दाधा घू। तर्हि दाधा इत्यत्र दापदेन किं ग्राह्यं तर्हि यदा कदाचित् तस्मिन् काले गुरुचरणाः पंडित मिश्रवर्याः प्रोफेसर राम मनोहर मिश्रवर्याः यदा कदाचित् माम् उद्दिश्य भूति टीकां यदा पाठितवन्तः ते अध्यापयन् तस्मिन् काले तैरुक्तं दापदेन चत्वारः धातवः गृहीतव्याः धापदेन द्वौ धातौ गृहीतव्यौ। मन्येहं भवद्भिः श्रुतमासीत् दा धा घोदापित सूत्रे दा इत्यस्य कोऽर्थः तर्हि दारूपाः धारूपाः इत्युक्तं वर्तते सूत्रे। कियन्तः दारूपाः सन्ति कियन्तः धारूपाः सन्ति सर्वं सम्भूय कथं भूतः समासः जेन दाधा इति रूपस्य सिद्धिः स्यात्। तर्हि तैरुक्तमासीत् दारूपाः इति चत्वारः सन्ति एकः डुदाई दाने द्वितीयः दाण दाने तृतीयः दो अवखण्डने चतुर्थः देंग रक्षणे इति चत्वारः धातवः तत्र दारूपाः सन्ति दा शब्देन गृहीताः भवन्ति। धारूपाः इति कथने कियन्तः धातवः गृहीताः भवन्ति द्वौ धातौ धारूप धा शब्देन गृहीतौ भवतः। तत्र दुधाई धारण पोषणयोः धारूपौ द्वौ धातु वर्तेते एकः धातुः दुधाई धारण पोषणयोः द्वितीयश्च धेटपाने। तर्हि चत्वारः धातवः दारूपाः द्वौ धातु धारूपौ वर्तेते। तर्हि सम्भूय किं भविष्यति दाधाः तदनन्तरं घू इति समासः तत्। तर्हि दाश्च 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 इति दा गुरुचरणैरुक्तमासीत्। तस्मिन् काले तत्त्वबोधिनी अपि मया दृष्टा। तत्त्वबोधिन्याम् एतत् सर्वम् आगतं। तत्त्वबोधिनीकारः दादा घोदाप सूत्रे लिखति दाश्च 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 इति दाः किन्तु तत्त्वबोधिन्यां वारत्रयम् आगतं दाश्च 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 इति। किन्तु उपरि आदौ एतस्मिन् सूत्रस्य प्रारम्भे एव ज्ञानेन्द्र सरस्वती तत्त्वबोधिनीकारः आदौ लिखति चत्वारः दारूपाः धातवः सन्ति किन्तु अग्रे यदा समासं करोति तदा केवलं वारत्रयं प्रयोगं करोति तत्त्वबोधिनीकारः दाश्च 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 किन्तु अग्रे आदौ लिखति चत्वारः धातवः डुदाई दाने दाण दाने दो अवखण्डने देंग रक्षणे किन्तु समासक्रमे धातुत्रयस्यैव प्रवेशं कारयति। अतः तत्त्वबोधिनी अत्र कथं संगता भविष्यति तत्त्वबोधिनी टीकायाः संगतिः कथं भविष्यति एतस्मिन् सन्दर्भे गुरुचरणानां वाक्यमेव प्रमाणं वर्तते। तैरुक्तमासीत् यतो हि यदागम परिभाषा विषये बहुवारं ते व्याख्यानं कृतवन्तः मया तत्र श्रुतम् अहं साक्षी आसम्। तर्हि दाश्च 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 इति दाः तर्हि गुरुचरणैरुक्तमासीत् अत्र किमप्यवशिष्टम्
उपलक्षणतया योज्यम वार चतुष्टयम अत्र योज्यम दाश्च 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 इति दा धाश्च धाश्च धौ दाश्च धाश्च धौ च इति एतेषां समाहारः आहोषित दाधाः। तर्हि दाश्च धाश्च धाश्च इति धौ अदाश्च धौ च इति दाधाः। अतएव वृत्तौ लिखितं दारूपाः धारूपाः धातवः घूसंज्ञकाः भवन्ति। अदाप अदाप इत्यस्य कोऽर्थः? अदाप इत्यत्रापि एकवचनं वर्तते। दाप दैपोर बिना दाप दैपौ बिना इति लिखितमस्ति। तर्हि दाप लौने दैप शोधने एतद् भिन्नाः दारूपाः चत्वारः धातवः धारूपाश्च द्वौ धातु वर्तेते जेते धारूपाः सन्ति तेषां सर्वेषां धातूनां घूसंज्ञा भवति दाप दैपोर बिना इति वृत्तिः तावत् दादाघोदाप सूत्रे आगता वर्तते। मन्येऽहं भवद्भिः सर्वैः सम्यक्तया अवगतः एतावान् समासः। यः समासः गुरुचरणैः पूज्यपादैः मिश्रभागैः भूति टीका तत्त्वज्ञैः एवं भूतः समासः यः निर्दिष्टः आसीत्। एवं प्रकृत प्रसंगे प्रनिदाप ई अत्र दारूपाः धातवः घूसंज्ञकाः भवन्ति। अत्र दारूपत्वं नास्ति। दाप इत्यत्र दापरूपत्वम् आगतं दारूपत्वं नास्ति। अतः दारूपत्वाभावात् दापेर घूसंज्ञा न स्यात्। अतः इयं परिभाषा स्वीकर्तव्या यदागमास्तद्गुणीभूताः तद्ग्रहणेन गृह्यते इति मूलाभिप्रायः। एतत् सर्वमपि तात्पर्यं मौलिकं तात्पर्यं मया उपस्थापितं। किन्तु भूतिटीकाकारः अत्र किं वदति? एतदनन्तरं भूतिटीका प्रारभ्यते। भूतिटीकाकारः सर्वप्रथमम् अवतरणं खण्डयितुं चेष्टते। सः कथयति अवतरणम् इदानीं समीचीनं नास्ति। प्रणिदापयत् इत्यत्र दारूपस्य विधीयमाना घूसंज्ञा दापेर न स्यात् इति कथनं नागेशस्य इदं कथनं न समीचीनं वर्तते इति तात्याशास्त्री भूतिटीकाकारः इदानीं प्रतिपादयति। सः कथयति यत् प्रणिदाप इ इत्यवस्थायां दाप इत्यत्र दा घटकतया वर्तमानः यः दा तत्र दा इत्यत्र दारूपत्वं वर्तते। तर्हि घटकीभूतः दाप घटकीभूतः यः दा वर्तते तत्र दारूपत्वमस्ति। तद्गतस्य दारूपत्व विशिष्टस्य दा इत्यस्य घूसंज्ञा दादाघोदाप सूत्रेण भविष्यत्येव। तादृशं घूसंज्ञकम् आश्रित्य उपसर्गस्थात् निमित्तात् परस्य नेरनस्य अणत्वं भविष्यति। एतावता प्रणिदापेति प्रयोगस्य सिद्धिः भविष्यत्येव। किमर्थम् इयं परिभाषा आरभ्यते इति भूतिटीकाकाराणां मूलं प्रति अयम् आक्षेपः। मन्येऽहं भवद्भिः सर्वैः सम्यक्तया अवधारितं ज्ञातं च। अनेके विद्वांसः संलग्नाः सन्ति। अहं सुस्पष्टतया इदं वदामि यत् प्रणिदापयति इत्यत्र दाप घटकीभूतः यः दा तत्र दारूपत्वं वर्तते। तद्गतस्य दारूपत्व विशिष्टस्य दा इत्यस्य घूसंज्ञायां सत्यां तत्र उपसर्गस्थात् निमित्तात् परस्य प्रणिघटक नेर नस्य अणत्वं भविष्यत्येव। तदर्थं यदागमास्तद्गुणीभूताः तद्ग्रहणेन गृह्यन्ते। इयं परिभाषा नारब्धव्या इति भूतिटीकाकाराणां प्रथमम् आक्षेपः एतस्यां परिभाषायां वर्तते। तदनन्तरं भूतिटीकाकारः उत्तरयति। एतस्य उत्तरं किमस्ति? इयं परिभाषा निष्फला वर्तते, प्रयोजनरहिता वर्तते। एतस्याः परिभाषायाः नास्ति तत्र अणत्वं न स्यात् इति प्रयोजनं नास्ति इति प्रतिज्ञा वर्तते भूतिटीकाकारस्य। तदनन्तरं भवन्तः सर्वे शृण्वन्ति जानन्ति च। मन्येऽहं भवन्तः सर्वे काशिकेयाः। काश्यां बहुवारं श्रवणं कृतवन्तः भवन्तः सर्वे।
यत् एकं वाक्यं सर्वत्र प्रसिद्धं वर्तते तादृशं प्रसिद्धं वाक्यम् उररीकृत्य भूति टीकाकारः मौलिकम इदानीं संशोधयति, मूलं संशोधयति। मौलिकं यत् चिन्तनं तत् समीचीनं, प्रयोजनं यद् नागेश भट्टेन निरूपितं तत् समीचीनम्, एतत् सर्वम् अभिलक्ष्य भूति टीकाकारः इदानीम् उत्तरं ददाति। सः कथयति आगम समभिभ्याहारे आगम विशिष्टस्यैव अर्थवत्वम् इदं वाक्यं प्रथितं वर्तते। एतस्मिन् वाक्ये किं प्रमाणम् अहम् अग्रे विचारं करिष्यामि, विचारयिष्यामि। प्रमाण विषये सर्वप्रथमम् इदं वाक्यं स्वीकर्तव्यं। भूति टीकाकारः कथयति यदागमास्तद्गुणीभूताः तद्ग्रहणेन गृह्यन्ते इयं परिभाषा तदैव प्रयोजने युता भविष्यति यदा आगम समभिभ्याहारे आगम विशिष्टस्यैव अर्थवत्वम् इति अस्माभिः अंगीक्रियते। यदि आगम समभिभ्याहारे आगम विशिष्टस्य अर्थवत्वम् इदं वाक्यं नास्माभिः अभ्युपेयते तदा यदागमा इति परिभाषायाः प्रणिदापयति इदं प्रयोजनं नास्ति इति भूति टीकाकारस्य आशयः। तर्हि इदं वाक्यं यदि अंगीक्रियते यदागमास्तद्गुणीभूताः तद्ग्रहणेन गृह्यन्ते, एतावद् वाक्यम् अस्माभिः यदा अंगीक्रियते तदा प्रणिदापयति इत्यत्र प्रयोजनं कथम् आगमिष्यति। तर्हि आगम समभिभ्याहारे आगम विशिष्टस्य अर्थवत्वं, तर्हि दाप घटक दा इति अनर्थकः। आगमः कः? पुगागमः। तत् समभिभ्याहारे आगम विशिष्टः दाप, दाप एव अर्थवान्, तद् घटकः दा अनर्थकः। तर्हि अनर्थकस्य दा इत्यस्य दारूपत्वेपि दा इत्यस्य घूसंज्ञा किं न भविष्यति? कथं न भविष्यति? दादा घोदाप सूत्रे न लिखितं यद अर्थवतः दारूपस्यैव घूसंज्ञा भविष्यति, अनर्थकस्य दारूपस्य घूसंज्ञा न भविष्यति। एतस्यां वृत्तौ कुत्रचित् लिखितं नास्ति। यदि एतस्यां वृत्तौ इदं न लिखितं अर्थवत् अनर्थक उभय साधारणस्य दारूपस्य घूसंज्ञा चेत् स्यात् तदा आगम रहितस्य दा इत्यस्य अनर्थक्येपि दादा घोदाप सूत्रेण दारूपत्वमादाय तस्य घूसंज्ञा भविष्यत्येव। तादृशं घुत्वमाश्रित्य नेर्नस्य अणत्वं स्यात्, इयं परिभाषा निष्फला इति पुनः भविष्यति। अतः तत्र किं करणीयं यत् दादा घोदाप सूत्रस्य अर्थः तावत् तादृशः स्यात् जेन अर्थवतः दारूपस्यैव घूसंज्ञा स्यात्, अनर्थकस्य दा इत्यस्य घूसंज्ञा न स्यात्। कश्चन प्रयास अस्माभिः कर्तव्यः। तर्हि प्रयासः क्रियते। दादा घोदाप सूत्रे दा इत्यस्य आनपूर्व्याः उपादानं वर्तते, धा इत्यानपूर्व्याः उपादानं वर्तते, दा इति आनपूर्व्याः उपादानं वर्तते। आनपूर्व्यवच्छिन्न विषयता प्रयोजकं पदं वर्तते दा इति पदं, धा इति पदं। तर्हि आनपूर्व्यवच्छिन्न विषयता प्रयोजक पदं दाधा इति पदं, तत्पद घटितं सूत्रं दादा घोदाप सूत्रम, तस्मिन् सूत्रे अर्थवत् इति पदस्य उपस्थापनं भवति। अर्थवत् ग्रहणे नानर्थकस्य ग्रहणम्, इयं परिभाषा तत्र प्रवृत्ता भवति। इयं परिभाषा कुत्र प्रवर्तते? अर्थवत् ग्रहणे नानर्थकस्य ग्रहणम्, इयं परिभाषा कुत्र प्रवर्तते? आनपूर्व्यवच्छिन्न विषयता प्रयोजक पद घटिते शास्त्रे अर्थवत् ग्रहणे नानर्थकस्य ग्रहणम्, इयं परिभाषा प्रवृत्ता भवति। यदि अर्थवत् ग्रहणे नानर्थकस्य ग्रहणम्, इयं परिभाषा आनपूर्वी धर्मावच्छिन्न विषयता प्रयोजक पद घटिते शास्त्रे प्रवर्तते तदा दादा घोदाप इति सूत्रे दा इति आनपूर्व्यवच्छिन्न विषयता प्रयोजकं पदं, धा इत्यपि आनपूर्व्यवच्छिन्न विषयता प्रयोजकं पदं, समुदायः अपि आनपूर्वी धर्मावच्छिन्न विषयता प्रयोजक पदं वर्तते, समुदाय रूपं पदं। तादृशं आनपूर्व्यवच्छिन्न विषयता प्रयोजक पद घटितस्य शास्त्रस्य सत्वात् अर्थवत् ग्रहण परिभाषया तत्र अर्थवत् पदं गच्छति। तस्मात् सूत्रार्थः संपद्यते अर्थवतः दारूपस्य, अर्थवतः धारूपस्य घूसंज्ञा भवति दाप दैपोर्विना। यदि अर्थवतः दारूपस्य घूसंज्ञा भवति तर्हि प्रणिदाप यति इत्यत्र यः दाप वर्तते आगम समभिभ्याहारे आगम विशिष्टस्यैव अर्थवत्वं, तर्हि आगम विशिष्टः दाप इति अर्थवान् वर्तते, तद् घटकः दा इति अनर्थकः, अनर्थकस्य दा इत्यस्य घूसंज्ञा न भविष्यति।
यदि अनर्थकस्य दा इत्यस्य घूसंज्ञा न भविष्यति तदा दाप इत्यस्य घूसंज्ञा न स्यात् दारूपत्वाभावात्। दाप घटक दा इत्यत्र दारूपत्वं वर्तते किन्तु अर्थवत्वं नास्ति। अतः यत्र दारूपत्वं तत्र अर्थवत्वं नास्ति, यत्र अर्थवत्वं तत्र दारूपत्वं नास्ति। अतः दाप इत्यस्य दारूपत्वाभावात् अर्थवतः सत्त्वेपि दारूपत्वाभावात् प्रणिदाप दाप इत्यत्र घूसंज्ञा न स्यात्। दाप घटक दा इत्यत्र दारूपत्वेपि अर्थवत्वाभावात् तत्र दा इत्यस्य घूसंज्ञा न स्यात्। अतः प्रणिदाप इत्यत्र घूसंज्ञायाः अभावात् नेरगद नद पद पद घूमास्यति इत्यादि सूत्रेण नस्य अणत्वं न प्राप्तं स्यात्। यदि नस्य अणत्वं न भविष्यति तदा प्रणिदापयति इति प्रयोगस्य सिद्धि न स्यात्। अतः अवश्यम इयं परिभाषा स्वीकर्तव्या यदागमास् तद्गुणीभूताः तद्ग्रहणेन गृह्यन्ति इति भूतिकाराणाम् इदम् उत्तरं वर्तते। भवन्तः सर्वे शृण्वन्तु। अहम् अक्षरशः भूति टीकायाः वाक्यम् अहम् इदानीं श्रावयामि। कीदृशं वैदुष्यं वर्तते गुरुचरणानां सुस्पष्टतया तेषां व्याख्यानं भवति स्म, तदनुसारमेव अहं वदामि। भूतिकारः कथयति घूसंज्ञा सूत्रे विशिष्ट रूपोपादानेन अर्थवत् ग्रहण परिभाषया अर्थवद्दा शब्दस्य ग्रहणेन आगम समभिव्यहारे आगम विशिष्टस्यैव अर्थवत्वात् पुगुरहितस्य दाप घटक दा इत्यस्य अनर्थकत्वात् दापः इत्यत्र दारूपत्वाभावात् घूसंज्ञा न स्यात्। अतः यदागमा इति परिभाषा स्वीकर्तव्या। एतस्यां परिभाषायां प्रयोजने अर्थवत् ग्रहणे आगम समभिव्याहारे आगम विशिष्टस्यैव अर्थवत्वम् इदं वाक्यम् अवश्यम् अभ्युपेयम्। यदि आगम समभिव्याहारे आगम विशिष्टस्य अर्थवत्वम् इदं वाक्यं नाङ्गीक्रियते तदा इयं परिभाषा निष्फला भविष्यति, प्रयोजन रहिता भविष्यति। किन्तु अग्रे भूतिकारः कथयति आगम समभिव्याहारे आगम विशिष्टस्यैव अर्थवत्वम् अत्र का वाचो युक्तिः, किं प्रमाणं वर्तते। भवन्तः अपि कदाचित् प्रश्नं करिष्यन्ति, कुर्वन्ति च, यद् आगम समभिव्याहारे आगम विशिष्टस्यैव अर्थवत्वम् इदं वाक्यम् अस्माभिः नाभ्युपेयते, न स्वीक्रियते। यदि इदं वाक्यं न स्वीक्रियते तदा का क्षतिः। प्रणिदापयति इत्यत्र दाप घटक दा इत्यस्य भूसंज्ञा स्यात् दारूपत्वात्। दाप समुदायोप्यर्थवान् तदेकदेशः दा इत्यपि अर्थवान्। अतः अर्थवतः दा इत्यस्य घूसंज्ञा स्यात्। आगम संविव्याहारे आगम विशिष्टस्यैव अर्थवत्वं न आगम रहितस्य एवं भूतं वाक्यं परिभाषा वाक्यं नियम वाक्यं वा नास्माभिः अंगीक्रियते तदा का क्षतिः। मन्येऽहं भवताम् एक प्रश्नः कदाचित् स्यात् तदा किम् उत्तरं देयं। तदा स्वयमेव भूति टीकाकारः अग्रे उत्तरयति। सः कथयति आगम समभिव्याहारे आगम विशिष्टस्यैव अर्थवत्वं यदि इदं वाक्यं नास्माभिः अंगीक्रियते तदा स्या सिच सियूट स्या सिच तास सियूट इत्याकारकम् अज्जनगमां दृश गृहाम् इडवत् चिणवत् इट् च इत्याकारकं यत् सूत्रं तस्मिन् सूत्रे यद् भाष्यकारस्य तात्पर्यम् आगतं तत् तात्पर्यं सर्वथा विरुद्धं स्यात्। अतः स्यासिच सूत्रं स्यासिच सियूट तासिसु भावकर्मणे अज्जन गृहदृशां वा चिणवत् एवं भूतं यत् भावकर्म वाचक प्रकरणे इदं सूत्रमागतं तस्मिन् सूत्रे भाष्यकृता किं प्रतिपादितं तत्सर्वं भाष्यं विरुद्धं स्यात्। यदि आगम समभिव्याहारे आगम विशिष्टस्यैव अर्थवत्वम् इदं वाक्यं नास्माभिः अंगीक्रियते तर्हि तस्य भाष्यस्य तद्गतं भाष्यं किमस्ति। भगवान् भाष्यकारः स्यासिच सियूट तासिसु भावकर्मणे इत्यस्मिन् सूत्रे भगवान् भाष्यकारः कथयति भावकर्मवाचिनि प्रत्यये भावकर्मवाचिनि प्रत्यये परतः भावकर्मवाचिनि परतः जे स्यादयः इति भाष्यकृता उक्तम्। भावकर्मवाचित्वम् इति विशेषणं दत्तं कुत्र स्यादिषु
भाव कर्म वाचित्व विशिष्टा जे स्या तास प्रभृतयः प्रत्ययाः सन्ति तस्मिन् परतः चिणवद् भवति एतावान् सूत्रार्थः भगवता भाष्यकारेण कृतः स्यासिच स्यूट एतस्मिन् सूत्रे सूत्र व्याख्यावसरे। तर्हि भाव कर्म वाचिनि परतः जे स्यादयः एवं भूते अर्थे कृते भगवान भाष्यकारः अग्रे वदति एवं भूते अर्थे स्यूड अविशेषितः स्यात्। स्यूड अविशेषितः स्यात्। स्यूड इत्यत्र भाव कर्म वाचित्व रूप विशेषणेन विशिष्टः न स्यात् इति भाष्यकृता उक्तम्। भाविशिष्ट प्रयोग सिद्धिः भाविशिष्ट। भाविशिष्ट इत्यत्र स्यूट इत्यस्य आगमो भवति। लिंग लकारः आर्धातुक लकारः। आर्धातुक लिंग लकारः इदानीं भूधातुः अकर्मकः तर्हि भावस्य वाचकः। तर्हि भाववाचकः लकारः लिंग लकारः आर्धातुक लकारः। तादृशम् आर्धातुक लिंग लकारम् उद्दिश्य अत्र स्यूडागमो भवति। तर्हि भाव कर्म वाचित्वं स्यूड रहितस्य आगम रहितस्य लिंग लकारस्य भाव कर्म वाचित्वं नास्ति। यदि आगम रहितस्यापि अर्थवत्वं स्यात् कदाचित् आगम रहितस्य अर्थवत्वं स्यात् तर्हि आगम रहितः भाविशिष्ट इत्यत्र लिंग लकारः स्यूड रहितः लिंग लकारोपि अर्थवान् स्यात् तर्हि तस्य अर्थवत्वे सति भाव कर्म वाचित्वं लिंग लकारस्य स्यात्। तर्हि लिंग लकारः भाव कर्म वाची स्यात् तर्हि भाव कर्म वाचित्व विशेषणेन अयं विशिष्टः एव स्यात्। स्यूट भाव कर्म वाचित्व विशिष्टः एव स्यात्। भाव कर्म वाचित्व विशेषेण विशिष्ट स्यूट न स्यात् स्यूड अविशेषितः स्यात् इत्याकारकं यद् भाष्यं तद् भाष्यं सर्वथा विरुद्धं स्यात्। अतः आगम समभिव्यहारे आगम विशिष्टस्य अर्थवत्वम् यदि नाङ्गीक्रियते तदा स्यूड भाव कर्म वाचिनि परतः जे स्यादयः एतस् एवं भूते अर्थे कृते स्यूड अविशेषितः स्यात् भाव कर्म वाचित्व विशेषणेन स्यूड अविशेषितः स्यात् इत्याकारकं भाष्यं सर्वथा असंगतं स्यात्। यदि एतादृशं वाक्यं स्वीक्रियते आगम समभिव्यहारे आगम विशिष्टस्यैव अर्थवत्वं यदि स्वीक्रियते तर्हि आगम समभिव्यहारे आगम विशिष्टस्य स्यूड विशिष्टस्य लिंग लकारस्य समग्रस्यैव अर्थवत्वं तस्य एकदेशः। स्यूट विशिष्ट लिंग लकारः भाव कर्म वाची न केवलं लिंग लकारः भाव कर्म वाची। अतः लिंग लकारः भाव कर्म वाची अस्तेव नहीं। अतएव भाव कर्म वाचित्व विशेषणेन स्यूड विशेषितो न भवति। इदं भाष्यं सुतरां संगच्छते। अतः भाव कर्म वाचिनि प्रत्यये भाव कर्म वाचिनि परतः जे स्यादयः एवं भूते अर्थे कृते स्यूड अविशेषित स्यात् एतस्य भाष्यस्य संगतिः तदैव भविष्यति यदा आगम समभिव्यहारे आगम विशिष्टस्यैव अर्थवत्वम् अस्माभिः अंगीक्रियते। अतः अवश्यम् आगम समभिव्यहारे आगम विशिष्टस्य अर्थवत्वं स्वीकर्तव्यम्। अतएव भूतिकारः सुस्पष्टम् अत्र निगदति लिखति स्यूड अविशेषित स्यात् इत्युक्तिः असंगता स्यात्। एवञ्च स्यूड समभिव्यहारे तद्रहितस्य लिंग लकारस्य भाव कर्म वाचकत्वाभावात् भाव कर्म वाचकत्व रूप विशेषणेन विशिष्टं न स्यात्। यदि आगम समभिव्यहारे इति न्यायः न स्वीक्रियते तर्हि स्यूट इत्यस्यापि भाव कर्म वाचित्वं लिंग लकारस्यापि भाव कर्म वाचित्वं तर्हि भाव कर्म वाची यः लिंग लकारः तत्परतः जे स्यादयः तदा स्यूट इति भविष्यत्येव। इदं भाष्यं सर्वथा विरुद्धं भविष्यति। अतः एतद् भाष्यानुरोधेन अत्र कल्पनीयं यत् आगम समभिव्यहारे आगम विशिष्टस्यैव अर्थवत्वम् इति स्वीकर्तव्यम्। यदि आगम समभिव्यहारे आगम विशिष्टस्यैव अर्थवत्वं स्वीक्रियते तदा प्रणिदापयति इत्यत्र पुगागम समभिव्यहारे आगम विशिष्टस्य
दाप इत्यस्यैव अर्थवत्वं तदरहितस्य दा इत्यस्य सर्वथा अनर्थकं तर्हि दारूपत्वेपि अर्थवत्वाभावात् तस्य घूसंज्ञा न स्यात्। अतः यदागमास्तद्गुणीभूताः तद्ग्रहणेन गृह्यन्ते इयं परिभाषा अवश्यं स्वीकर्तव्या इति भूतिटीकाकाराणाम् अभिप्रायः। किंच अग्रे स्वयमेव अग्रे भूतिटीकाकारः न केवलं भाष्यं प्रमाणं स्यासि च स्यूट सूत्रस्थं यद्भाष्यं भावकर्म वाचिनी परतः जे स्यादयः तत्र एवं भूते अर्थे स्यूड विशेषितः स्यात्। एतादृशं यद्भाष्यं न केवलं प्रमाणम् अपितु लक्ष्यमपि प्रमाणं वर्तते। अतः भूतिकारः न केवलं भाष्यं प्रमाणम् उपन्यस्यति आगमसमभिभ्यादिति वाक्यप्रमाणे अपितु लक्ष्यमपि एतस्मिन् वाक्ये प्रमाणं विद्यते। अतः तादृशं लक्ष्यम् इदानीम् उपस्थापयति। भवद्भिः श्रुतमासीत् कदाचित् ज्ञातमासीत् यदि भवन्तः परिभाषेन्दुशेखरस्य भूतिटीकां कदाचित् पश्यन्ति पठन्ति पाठयन्ति तदा अवश्यं न केवलं भाष्य प्रमाणं श्रीमद्भिः दृष्टम् अपितु लक्ष्यमपि प्रमाणं भवति। कुत्र प्रमाणम् आगम समभिव्यहारे आगम विशिष्टस्यैव अर्थवत्वम् एतस्मिन् सन्दर्भे तत्र लक्ष्यम् अपि प्रमाणं विद्यते। तत्र लक्ष्यं किमस्ति भवद्भिः श्रुतमासीत् एकं लक्ष्यं सिद्ध्यति अन्वत्र अन्वत्र इत्यत्र अनु अत्र इति ञण भवति। तत्र अन्वत् इत्यत्र न उ अनु इति नय समासः उ इति निपात संज्ञकः उ इति निपातः एकोच निपातः तर्हि एकाच निपातः उ इति चादिगणे पठितत्वात् अयम् उकारः चादिगण पठितान् पूर्वी सदृशान् पूर्वी मत्व विशिष्टः चादिगण पठितान् पूर्वी सदृशान् पूर्वीमान् अयम् उकारः। अतः अयम् उकारः अनुघटक उकारः निपात वर्तते। निपातेन साकं नय समासः न उ अनु नुणागमः अचि परतः तस्मात् नुडचि सूत्रेण नुणागमो भवति। नुणागमे कृते सति अनु इति प्रयोगः भवति। तदनन्तरम् अत्र इति योज्यते। इदं वाक्यम् अनु अत्र न उ अनु तदनन्तरम् अत्र अत्र किं भवति अनु अत्र इत्यत्र यद्यपि उ निपात वर्तते नुट आगमः वर्तते उ निपात वर्तते। निपातस्य उ इत्यस्य यदि निपात एकाजनांग सूत्रेण प्रगहि संज्ञा स्यात् तदा प्लुतप्रगह्याच नित्यं सूत्रेण प्रकृति भावो भविष्यति। यदि प्रकृति भाव स्यात् तदा अन्वत्र इत्यत्र उकारस्य स्थाने अचि परतः यण न स्यात् अपितु प्रकृति भाव स्यात् किंतु न प्रकृति भाव घटितं रूपं क्वचित् दृश्यते। सर्वत्रापि एतादृशं रूपं दृश्यते यण घटितं। यद्यपि अस्ति निपात एतस्य प्रगहि संज्ञा कथं न भवति। यदि निपातः वर्तते एकोज तर्हि निपात एकाजनांग सूत्रेण प्रगहि संज्ञा कथं न भवति। तदा भवद्भिर्वक्तव्यं यद् निपात एकाजनांग इत्यस्मिन् सूत्रेपि अर्थवत् ग्रहणेनानर्थकस्य ग्रहणम् इयं परिभाषा तत्रापि प्रवर्तते। तदा भवद्भिः कदाचित् प्रश्नः उपस्थाप्यते। कदाचित् भवद्भिः प्रश्नः उपस्थाप्यताम् यत् निपात एकाजनांग इत्यस्मिन् सूत्रे आन पूर्वव्यवच्छिन्न विषयता प्रयोजकं पदं न वर्तते जेन तत्पद घटितम् इदं सूत्रं स्यात् जेन अर्थवत् ग्रहण परिभाषायाः प्रवृत्ति अवसरः स्यात्। अतः अर्थवत् ग्रहण परिभाषायाः यत् प्रवृत्ति बीजं वर्तते किमस्ति प्रवृत्ति बीजम् आन पूर्वी धर्मावच्छिन्न विषयता प्रयोजक पद घटितत्वम् यत् शास्त्रं घटितं यत् शास्त्रं तत्र इयं परिभाषा। तर्हि आन पूर्वव्यवच्छिन्न विषयता प्रयोजकं पदं निपात एकाजनांग इत्यस्मिन् सूत्रे नास्तीति। नो चेत् तदा अर्थवत् परिभाषा न गमिष्यति। तर्हि अनर्थकस्यापि निपातस्य प्रगहि संज्ञा भविष्यति। तर्हि अनु इत्यत्र यः उकारः सः उकारः अनर्थकः
तस्यापि प्रगै संज्ञा स्यात् जेन प्रकृति भाव स्यात् कथम यण भवति। अतः अवश्यम स्वीकर्तव्यम यत् निपात एकाजनांग इत्यस्मिन् सूत्रे अर्थवत् ग्रहण परिभाषया अर्थवत् पदम गच्छति। तर्हि आनपूर्व्यवच्छिन्न विषयता प्रयोजकम पदम निपात पदम वर्तते। साक्षात् आनपूर्वी धर्मावच्छिन्न विषयता प्रयोजकम पदम निपात पदम नास्ति, किंतु परंपरया आनपूर्वी धर्मावच्छिन्न विषयता प्रयोजकम पदम वर्तते। निपात पदम निपात पदवति सक्तम निपात पदवान वर्तते अकारः इकारः उकारः। तर्हि अयम् इकारः उकारः निपात पदवत्वावच्छिन्न प्रकारता निरूपित विशेषतावान वर्तते। तर्हि निपात पदवत्वावच्छिन्न प्रयोजक पदम वर्तते, न निपातत्वावच्छिन्न प्रयोजकम पदम, किंतु परंपरया निपातत्वावच्छिन्न निपातत्वं यः आनपूर्वी धर्मः तद्धर्मावच्छिन्न विषयता प्रयोजकम परंपरया पदम वर्तते निपात पदम। अतः तादृशम आनपूर्वी धर्मावच्छिन्न विषयता प्रयोजक पद घटितस्य सत्वात् निपात एकाजनांग इत्यस्मिन् सूत्रे अर्थवत् ग्रहण परिभाषायाः प्रवृत्तेः सत्वात् तत्र अर्थवतः निपातस्य प्रगै संज्ञा भवति। अनु अत्र इत्यत्र यः उकार वर्तते सः उकारः अनर्थकः। कथम आगम समभिव्याहारे आगम विशिष्टस्यैव अर्थवत्वम्। आगमः कः? नुडागमः। तत्समभिव्याहारे नुड रहितस्य उ इत्यस्य अनर्थकत्वात् अनर्थकस्य निपातस्य सत्वात् अनर्थकस्य निपातस्य प्रगै संज्ञा निपात एकाजनांग सूत्रेण न भविष्यति। अतः प्रगै संज्ञायाः अभावात् तत्र प्रकृति भावः न स्यात्, एतावता यण् भविष्यत्येव। अतः अन्वत्र इति प्रयोगः सिद्ध्यति। यदि अर्थवत् ग्रहणे नानर्थकस्य ग्रहणम् इदं वाक्यं नास्माभिः स्वीक्रियते तदा अन्वत्र इत्यत्र नुडागमोऽपि सार्थकः उकारोऽपि निपातः सार्थकः। अतः सार्थकं निपातम् उकारम् उद्दिश्य प्रगै संज्ञायां संजातायां प्रकृतिभावस्य सत्त्वे ञण् न स्यात्। अन्वत्र इति प्रयोग सिद्धि न स्यात्। अतः अन्वत्र इत्यस्य प्रयोग सिद्ध्यर्थम् अवश्यम अस्माभिः अर्थवत् ग्रहणे नादर्थकस्य ग्रहणम् इयं परिभाषा इदं वाक्यं वा अवश्यम् अस्माभिः स्वीकर्तव्यम्। अतः प्रणिदापयति इत्यत्रापि दाप घटकस्य दा इत्यस्य अनर्थकतया तस्य घू संज्ञा न स्यात्। अतः दाप समुदाये दारूपत्वस्य आरोपणार्थम् आरोपकरणार्थम यदागमास्तद्गुणीभूता इयं परिभाषा स्वीकर्तव्या एव। अतः इयं परिभाषा सफला न निष्फला इति भूति टीकाकाराणाम् आशयः। किंच अग्रेपि भूति टीकाकारः विचारयति, सः कथयति न केवलं लक्ष्यं प्रमाणं नास्ति, केवलं भाष्यं प्रमाणं नास्ति, अपरम अपि प्रमाणम्। अपरम किं प्रमाणं? रामाणाम इत्यत्र रामाणाम इत्यपि प्रमाणं। राम शब्दात् आम विभक्तिः, ह्रस्व नद्यापो नुट सूत्रेण नुडागमः। राम नुट आम इत्यवस्थायाम् उकारस्य टकारस्य अनुबन्धस्य लोपे जाते राम न आम इत्यवस्थायां यचिभम सूत्रेण अजादि प्रत्ययः आम प्रत्ययः तस्य तस्मिन् परतः तदव्यवहित पूर्वत्व विशिष्टस्य राम न इति समुदायस्य भासंज्ञायां संजातायाम् अल्लोपोनः सूत्रेण मकारोत्तर अनघटकस्य मकारोत्तरवर्तिनः अकारस्य लोपापत्तिः लोपे जाते रामाणाम इति प्रयोगस्य सिद्धिः न स्यात्। अतः अवश्यं स्वीकर्तव्यम् आगम समभिव्याहारे आगम विशिष्टस्यैव अर्थवत्वम्। तर्हि आगमः रामाणां नुडागमः तत्समभिव्याहारे आगम सहितस्य नाम इत्यस्यैव अर्थवत्वम्। तद् घटरहितः नुट रहितः आम अनर्थकः अनर्थकस्य आम इत्यस्य यचिभम सूत्रेण ग्रहणं न भविष्यति। अतः भासंज्ञायाः भासंज्ञा न भविष्यति। अतः भत्वाभावात् अल्लोपोनः सूत्रेण रामन इत्यत्र मकारोत्तरवर्ती अकारस्य लोपः न स्यात्।
न भविष्यति जेन रामाणाम इति प्रयोगस्य सिद्धि भविष्यत्येव अत्रापि महान् संदेहः। यदा गुरुचरणाः आसन् पंडितप्रवराः अस्माकं गुरवः प्रोफेसर मिश्र महाभागा यदा काश्यां ते आसन् अध्यापन कर्मणि सर्वथा रताः आसन् तेषां सन्निधे कदाचित् अहं गतवान् आसम्। मया ते पृष्टाः यत् यचिभं सूत्रे अर्थवत् ग्रहण परिभाषा कथं प्रवृत्ता भवति यतो हि यत्र आन्पूर्व्यवच्छिन्न विषयता प्रयोजकं पदं न दृश्यते। यदि आन्पूर्वी धर्मावच्छिन्न विषयता प्रयोजकं पदं नास्ति तदा अनर्थकस्यापि अचः ग्रहणं भविष्यति। अतः भक्षितेऽपि लशुनेन शान्तो व्याधि इति धिया रामाणामित्यत्र दोषस्य तादवस्थ्यमस्तेव कथं यचिभं सूत्रे अर्थवत् परिभाषायाः संचारः भूतिटीकाकारेण कृतः एतावान् कदाचित् संदेहः मया उपस्थापितः तेषां सन्निधौ आसीत्। किन्तु तैः उत्तरितं यथा निपात एकाजनांग सूत्रे निपात पदम परंपरया आन्पूर्वी धर्मावच्छिन्न विषयता प्रयोजकं पदम वर्तते तद्वदेव यचिभम इत्यत्र यः अचित्याकारकं पदम वर्तते सप्तम्यन्तं पदम अचि तत्र प्रातिपदिकं यद् वर्तते अच तदपि पदम यद्यपि साक्षात् आन्पूर्व्यवच्छिन्न विषयता प्रयोजकं नास्ति किंतु परंपरया आन्पूर्वी धर्मावच्छिन्न विषयता प्रयोजकं पदं वर्तते अतः तत्र अर्थवत् ग्रहण परिभाषा प्रवृत्ता भविष्यति। अनर्थकस्य आमः इत्यस्य सत्त्वे भासंज्ञा न भविष्यति। जेन राम न इत्यत्र मकारोत्तरवर्तिनः अकारस्य लोपः न भविष्यति। जेन रामाणाम् इति प्रयोगस्य सिद्धिः भविष्यति इति गुरुचरणैः कदाचित् उत्तरितमासीत्। सर्वोऽपि प्रसंगः मया भवतां पक्षे समक्षे उद्भावितः। इदानीं भवन्तः विचारयन्तु। मन्येऽहं नैके विद्वांसः संलग्नाः सन्नद्धाः सन्ति। भवतां सर्वेषां समक्षम् एकं जिज्ञास्यम् अहम् उपस्थाप्य तदनन्तरम् उत्तरं तस्य जिज्ञास्यस्य उत्तरम् अहं प्रदास्यामि यथा परम्परम्। तर्हि जिज्ञास्यं किमस्ति? भूतिटीकायां प्रणिदापयेत् इत्यत्र भूतिटीकायाम् उक्तं यद्दाप घटक दा इति अनर्थकः। दाप घटक दा आगम रहितः दा अनर्थकः। आगम सहितः दाप इति सार्थकः। घिमिरे तोयनाथ घिमिरे संकल्पनाथ झा अखिलेश द्विवेदी एवं भूताः नैके विद्वांसः मां पश्यन्ति। सर्वान् उद्दिश्य अहं वदामि यत् प्रणिदापयेत् इत्यत्र यः दाप वर्तते सः अर्थवान् आगम सहितत्वात्। दाप घटक दा अनर्थकः आगम रहितत्वात्। आगम समभिव्यहारे आगम विशिष्टस्यैव अर्थवत्वम् इति सिद्धान्तस्य स्वीकृतत्वात् इति भूतिटीकाकाराणाम् आशयः वर्तते। तदनन्तरम् अस्माकम् आक्षेपः तत्र समुदाये कीदृशम् अर्थवत्वं यत् अर्थवत्वम् अवयवे नास्ति। दाप इत्यत्र दाप इति अर्थवान् आगम सहितत्वात्। दाप घटक दा अनर्थकः आगम रहितत्वात्। किन्तु दाप इति अर्थवान् वर्तते तर्हि अर्थवत्वं नाम किं? कीदृशम् अर्थवत्वम् अभीप्सितं वर्तते, चिकीर्षितं वर्तते। यदर्थवत्वम् आगम विशिष्टे वर्तते, आगम रहिते न वर्तते, तादृशम् अर्थवत्वम् इदानीं परिष्करणीयम् इति कदाचित् प्रश्नः आगतः आसीत्। बहुवारं काश्याम् अयं प्रश्नः आगतः आसीत्। आगतो विद्यते। सम्प्रत्यपि ये परम्पराम् अवगच्छन्ति ते अवश्यम् एतादृशं प्रश्नं कुर्वन्ति यद् दाप प्रणिदापयेत् इत्यत्र दाप समुदाये अर्थवत्वं तद् घटकीभूते दा इत्यत्र तादृशम् अर्थवत्वं नास्ति। किन्तु तद् अर्थवत्वं कीदृशं वर्तते तदा अहं वदामि। भवन्तः सावधानाः स्युः। अहं प्रणिदापयेत् इत्यत्र दाप इति समुदाये
आगम विशिष्टे यदर्थवत्वं वर्तते तदर्थवत्वम् अहम उपस्थापयामि। अर्थ विषय बोधजनकत्व प्रकारक तात्पर्य विशेष्यत्वम अर्थवत्वम। किन नाम अर्थवत्वम? अर्थ विषय बोधजनकत्व प्रकारक तात्पर्य विशेष्यत्वम। अर्थ प्रणिदापयति इत्यत्र दाप शब्दः अर्थ विषयकं बोधम जनयति एतादृशं तात्पर्यं वर्तते। विदुषां शिष्टानाम् इदं तात्पर्यं दाप इत्याकारकं पदम दाप इत्याकारकः शब्दः अर्थ विषयकं बोधम जनयति। अतः अर्थ विषयक बोधजनकत्व प्रकारक तात्पर्य विशेष्यता दाप समुदाये वर्तते द शब्दे नास्ति। अतः दाप घटक दा अनर्थकः। यदि कदाचित् कश्चित् जनः विद्वान् प्रक्षति यद भवान भक्ति दाप सार्थकः तद घटक दा अनर्थकः तदा भवन्तः प्रक्षन्तु किन्नामर्थवत्वं यदर्थवत्वं दापि इति समुदाये वर्तते तद घटके दा इत्यत्र न वर्तते तदा भवद्भिः यथाशीघ्रं वक्तव्यं यत् अर्थविषयक बोधजनकत्व प्रकारक तात्पर्य विशेष्यत्वम् एतादृशं यदर्थवत्वं तदर्थवत्वं दाप समुदाये वर्तते तद घटके दा इत्यत्र नास्ति। किन्तु अस्ति एकः सिद्धान्तः येन सिद्धान्तेन अर्थविषयक बोधजनकत्व प्रकारक तात्पर्य विशेष्यत्व रूपम अर्थवत्वं दाप घटक दा इत्यत्रापि प्राप्तं भविष्यति। सः सिद्धान्तः कः? समुदायः प्रत्येकानतिरिक्तः। समुदायस्य प्रत्येकानतिरिक्तत्वं स्वीक्रियते। समुदायः अवयवा भिन्नः अवयवस्तु समुदाय भिन्नः किन्तु अयं समुदायः अवयवानतिरिक्तः अवयवातिरिक्तः समुदायः नास्त्यति अवयवस्वरूपेव। तर्हि समुदायः प्रत्येकानतिरिक्तः अभिन्नः। यदि समुदायस्य अवयवेन साकं भेदो नास्ति तर्हि अवयव समुदायगत धर्माः अवयवे स्वयमेव भासमानाः भविष्यन्ति।